विषयः नाम वासुदेवक इति शब्दस्य व्युत्पत्तिः अत्र किमर्थं कृतः कारण तत् पूर्वमेव सिद्धमस्ति कथं सिद्धं भवति वसुदेवः वसुदेव शब्दात् ऋष्यन्धक वृष्णिकुरुभ्यश्च इति एकं सूत्रम् अस्माभिः पूर्वं पठितमस्ति तत्र वृष्णि इति कुरु वृष्णिवंशे जातः अस्ति वसुदेवः तेन कारणेन वसुदेव शब्दात् अण् प्रत्ययः तु भवत्येव अण्प्रत्ययः भूत्वा वासुदेव इति शब्दः भवति चेत् तस्मात् गोत्रक्षत्रियाख्येभ्यो बहुलं वुञ् इति सूत्रेण वुञ् प्रत्ययः भवति वुञ् प्रत्ययः भवति चेदपि वुन् प्रत्ययः भवति चेदपि रूपं तु समानमेव भवति कारणं वु इत्यस्य अक आदेशः वुन् इत्यत्रापि अक भवति वुञ् इत्यत्रापि अक भवति तर्हि वासुदेवक इति शब्दः पूर्वमेव सिद्धम् अस्ति तेन कारणेन अत्र वासुदेवग्रहणं व्यर्थम् इति एकः पक्षः अत्र वासुदेवशब्दः व्यर्थः इति पश्यतु कारण वासुदेवकः इति शब्दः पूर्वसूत्रेणैव प्राप्ते पुनः वासुदेवशब्दस्य निष्पत्तिः व्युत्पत्तिः वस्तुतः व्यर्थः इति अस्ति तर्हि अत्र आचार्यः बालमनोरमाकारः तत्र एतस्य एकं विवरणं करोति अत्र वासुदेवशब्दः आनन्दवासुदेवशब्दः नास्ति अत्र यः वासुदेवशब्दः अस्ति अस्मिन् सूत्रे सः शब्दः कीदृशः शब्दः नास्ति यदा वसुदेवस्य अपत्यं वासुदेव इति वासुदेवः नास्ति अत्र भिन्नः वासुदेवः अस्ति तर्हि अस्य विग्रहवाक्यं किं भवति इति वयं पश्यामः किञ्चित् इण्ट्रेस्टिङ्ग् अस्ति इति अहम् अत्र प्रतिपादितवान् मनोरमा किञ्चित् कौतुकमस्ति तेन पश्यतु अपरस्य वासुदेवशब्दस्य वसुदेवस्य अपत्यं वासुदेवः इति वयं जानीमः एव तत्र किमपि नवीनं नास्ति अत्र वैशिष्ट्यं नाम पश्यतु अत्र किन्तु अनन्दो वासुदेवो अत्र न गृह्यते मनोरमा किन्तु यस्मिन् समस्तं वसति यो वा समस्ते वसति सः वासु पश्यतु वासु इति शब्दः वासु इत्यस्य विग्रहः कथमस्ति यस्मिन् समस्तं वसति अथवा समस्ते वसति यः यो वा समस्ते वसति भगवान् अर्थात् भगवती सर्वं वसति अथवा भगवान् सर्वस्मिन् वसति उभयमपि भवति अर्थात् पश्यतु यस्मिन् समस्तं वसति अथवा यो वा समस्ते वसति स वासुः स च असौ देवश्च इति कर्मधारय तत्पुरुषसमासः स च असौ देवश्च इति व्युत्पत्त्या वासुदेवशब्दः अयं भगवति योगरूढ एवेति न दोषः अयं शब्दः भिन्नः अयं योगरूढः शब्दः अयं योगरूढः शब्दः तत्र कथं कस्मिन् अर्थे भगवान् इत्यर्थे भगवति योगरूढः एव इति न दोषः तर्हि एतस्य प्रमाणं किम् इदानीं ज्ञातं खलु वासुदेवः नास्ति अत्र वासु स एव देवः वासुदेवः इति अस्ति उक्तं च भाष्ये नैषा क्षत्रियाख्या संज्ञा एषा तत्र भवतः इति एषा क्षत्रियाख्या संज्ञा नास्ति इति अर्थात् अयम् इदं तदा वासुदेवः इति संज्ञा नास्ति इत्यर्थः तथा नास्ति इत्यर्थः तर्हि वासुदेवशब्दस्य एक अपरव्याख्या इदानीम् अस्माभिः अद्य प्राप्ता इत्यर्थः वासुदेवशब्दस्य एषा अपरा व्याख्या अस्ति अग्रिममस्ति गोत्रक्षत्रियाख्येभ्यो बहुलं भुज्य इदानीं मया उक्तं तत् सूत्रम् इदानीमेव आगतं कारणं यदा वासुदेवशब्दः अनन्दमस्ति चेत् गोत्रक्षत्रियाख्येभ्यो बहुलं भुज्यति सूत्रेण भुज्य भवितुमर्हति इति तत्सूत्रमस्ति एतत् गोत्रक्षत्रियाख्येभ्यो बहुलं भुज्यति अर्थात् अणः अपवादः अण् प्रत्ययस्य अपवादः कः अर्थः परत्वात् वृद्धात् छं बाधते अत्र
किं भवति वृद्धाच्छं बाधते इत्युक्ते वृद्धाच्छः इति सूत्रं तत्पूर्वं वयं दृष्टवन्तः वृद्धाच्छः इति सूत्रमपि एतेन सूत्रेण बाधते इत्यर्थः अर्थात् अण् प्रत्ययस्य अपवादः परत्वाद् वृद्धाच्छं बाधते तदपि उक्तं तत्र सूत्रस्य विवरणम् अस्ति तत्र पश्यामः गोत्र प्रत्ययान्तेभ्यः क्षत्रियवाजिभ्यश्च उक्तविषये नाम भक्तिविषये किं भवति बहुलं बहुलमिति शब्दः विकल्पेन इत्यर्थः बहुलमिति शब्दस्य विकल्पेन इत्यर्थः बहुलं गुञ्जस्याद् इत्यर्थः बहुलं विकल्पेन कः प्रत्ययः भवति गुञ्जप्रत्ययः भवति बहुलं बहुलमिति वस्तुतः वैकल्पमित्यपि तथा नास्ति वयं पूर्वं जानी पूर्वमेव वयं उक्तवन्तः सूत्रेषु बहुलग्रहणम् इत्यस्य आशयः क्वचित् प्रवृत्ति क्वचित् अप्रवृत्ति क्वचित् विभाषा क्वचित् अन्यदेव इति चतुर्विधं बाहुलकं वदन्ति इति अस्ति बहुलशब्दस्य अर्थः एते प्रत्ययाः बहुलरूपेण बहुलतया ये प्रत्ययाः विधीयन्ते तेषां प्रत्ययानां क्वचित् प्रवृत्ति भवति कुत्रचित् कुत्रचित् प्रवृत्ति न भवति कुत्रचित् विकल्पेन प्रवृत्ति भवति कुत्रचित् अन्यदेव भवति इति बहुलग्रहणं तत्र किं वदति चतुर्विधं तत्र बाहुलकं वदन्ति इति अस्ति तर्हि बहुलम् अस्ति किं गुञ्जप्रत्ययः केभ्यः शब्देभ्यः गोत्रप्रत्ययान्तेभ्यः शब्देभ्यः क्षत्रियवाचिभ्यः शब्देभ्यः उक्तविषये इत्युक्ते भक्तिः इति अस्य इत्यर्थे गुञ्जप्रत्ययः स्यात् अत्र इह न पारिभाषिकं गोत्रम् इत्यपि उक्तम् अत्र पारिभाषिकगोत्रं नास्ति पारिभाषिकगोत्रम् इत्युक्ते वयम् आरम्भे पठितवन्तः गोत्रसंज्ञा गोत्रमिति अत्र लौकिकव्यवहारे यद् गोत्रमस्ति पुत्रपौत्रादि इति गोत्रं टेक्निकल् गोत्रं नास्ति पारिभाषिकगोत्रं नास्ति अत्र उदाहरणं पश्यतु ग्लुजुकायनः नाम कश्चन ग्लुजुकायनः इति कस्यचित् नाम एषः शब्दः पूर्वमागतः ग्लुजुकायनः ग्लुजुकायनि भक्तिः अस्य इति विग्रहः ग्लुजुकायनि इति शब्दः तद् वस्तुतः गोत्रप्रत्ययान्तः शब्दः ग्लुजुकः ग्लुजुकः इति कश्चन ग्लुजुकस्य गोत्रापत्यमस्ति ग्लुजुकायनि इति फिन् प्रत्ययान्तः शब्दः अस्ति सः फिन् प्रत्ययान्तः शब्दः ग्लुजुकायनि फिनि प्रत्ययः तर्हि ग्लुजुक इति शब्दः ग्लुजुकशब्दात् ग्लुजुकायनि ग्लुजुकस्य गोत्रापत्यं गोत्र इति ग्लुजुकायनि शब्दः ग्लुजुकायनिः भक्तिः इत्यर्थे ग्लुजुकायन शब्दात् गुञ् प्रत्ययः भवति ग्लुजुकायन शब्दात् गुञ् प्रत्ययः भवति ग्लुजुकायन वु ग्लुजुकायन वु ग्लुजुकायन वु इति स्थिते ञित्तस्ति इति कृत्वा आदिवृद्धि तर्हि आदिवृद्धि भवति चेत् ग्लौजुकायन इति भवति ग्लौजुकायन इति शब्दः भवति ग्लौजुकायन वु इत्यस्य अक आदेशः युवोरनाकौ तर्हि ग्लौजुकायन अक ग्लौजुकायन अक यस्येति च इति अकारलोपः ग्लौजुकायनः इति रूपं भवति ग्लौजुकायन इति रूपं भवति ग्लौजुकायन इति रूपं भवति ग्लौजुकायनक इति गोत्रप्रत्ययान्तस्य उदाहरणं
क्षत्रियवाचकस्य उदाहरणमस्ति नाकुलकः इति उदाहरणम्। नाकुलकः नाकुलकः इत्युक्ते नकुलः भक्तिः अस्य। नकुलः भक्तिः अस्य इत्यर्थे नाकुलकः नकुलः भक्तिः अस्य इत्यर्थे नाकुलक इति शब्दः भवति। नकुल बुञ्ञ नकुल बुञ्ञ नकुल शब्दात् बुञ्ञ प्रत्ययः नकुलशब्दात् किं भवति पुञ्यप्रत्यये नाकुलक इति रूपं तत्र भवति। नाकुलक इति शब्दः भवति नकुल पुञ्य आदिवृद्धि नाकुल आदि। बहुलग्रहणात् न इह पश्यतु अहं पूर्वमेव उक्तवान् यत्र बहुलतया बहुलशब्दम् उपयुज्य प्रत्ययानां विधानं भवति ते प्रत्ययाः कुत्रचित् भवति कुत्रचित् न भवति। तर्हि पश्यतु पाणिनीयः पाणिनीयः इत्युक्ते कः अर्थः पाणिनीयः इत्युक्ते पाणिनि भक्तिः अस्य इति पाणिनीयः पाणिनि भक्तिः अस्य इति पाणिनीयः। अत्र किं न भवति अत्र तु गुञ्जप्रत्ययः न भवति किमर्थं तद् बहुलग्रहणं बहुलग्रहणात् नैक क्वचित् प्रवृत्ति क्वचित् अप्रवृत्ति क्वचित् प्रवृत्ति इत्यस्य उदाहरणं पूर्वमुक्तं क्वचित् अप्रवृत्ति अस्ति एतत् किं पाणिनि पाणिनि पाणिनः पाणिनि भक्तिः अस्ति पाणिनः भक्तिः अस्य इत्यर्थे तत्र छप् प्रत्ययः भवति छप् प्रत्ययः वृद्धाच्छ वृद्धाच्छ इति सूत्रेण छप् प्रत्ययः भवति। तर्हि छप् प्रत्यये इय आदेशे छप् प्रत्ययस्य इय इति आदेशः एव पाणिनीय इति रूपं भवति पाणिनीयः पाणिनीयः इति रूपं भवति। अहं पश्यामि इदानीं वयम् अत्र तिष्ठामः